सर्वेभ्यः नमो नमः। सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे वृत्तिभेदाः नाम 20 अध्यायं शृणुमः। समुत्थानां तु वृत्तीनां व्याख्यास्याम्यनुपूर्वशः यथा वस्तुद्भवं चैव काव्यानां च विकल्पनम् एकार्णवं जगत्कृत्वा भगवानच्युतो यदा छेदे स्म नागपत्यङ्गे लोकान् संक्षिप्य मायया अथ वीर्यमदोन्मत्ता वसुरौ मधुकैडभौ तर्जयामास दुर्देवं तरसा युद्धकाङ्क्षया निजबाहू विमृत्नन्तौ भूतभावनमक्षयं जानुभृर्मुष्टिभिश्चैव योधयामास तु प्रभुम् अभिद्रवन्तावन्योन्यं वाक्यैश्च परुषैस्तथा नानाधिक्षेपवचनैः कम्बयन्ता विबोधथिम् तयोर्नैकप्रकाराणि श्रुत्वा वाक्यानि गर्जतो किञ्चिदाकम्पितमना द्रुहिणो वाक्यमब्रवीत् किमियं भारती वृत्तिर्वाक्भिरेव प्रवर्तते उत्तरोत्तरसम्बद्धानन्विमौ निधनं नयः पितामहवच श्रुत्वा प्रोवाच मधुसूदनः कार्यहेतोर्मया ब्रह्मन् भारतीयं विनिर्मिता वदतां वाक्यभूयिष्ठा भारतीयं भविष्यति अहमेतौ निहन्मद्य इत्युक्त्वा वचनं हरिः शुद्धैरविकृतैरङ्गैः साङ्गहारैस्तदा भृशं योधयामास तौ दैत्यौ युद्धमार्गविशारदौ भूमिसंस्थानसंयोगैः पादन्यासैस्तदा हरेः अतिभारो भवेद् भूमेर्भारती तत्र निर्मिता वल्गितैशार्गधनुषस्तीव्रैर्दीप्ततरैरथ सत्त्वाधिकैरसम्भ्रान्तैः सात्वती तत्र निर्मिता विचित्रैरङ्गहारैस्तु देवो लीलासमुद्भवैः बबन्धयशिखापाशं कैशिकी तत्र निर्मिता संरम्भावेगबहुलैर्नानाचारी समुत्थितैः नियुद्धकरणैश्चित्रैर्निर्मितारभटी ततः यां यां देवः समाचष्टे क्रियां वृत्तिषु संस्थितां तां तदर्थानुगैर्वाक्यैर्द्रुहिणः प्रत्यपूजयत् यदा हतौ तावसुरौ हरिणा मधुकैडभौ उक्तवांस्तु तदा ब्रह्मा नारायणमरिन्दमम् अहो विचित्रैर्विशदैः स्फुटैः सललितैरपि अङ्गहारैः कृतं देव त्वया दानवनाशनं तस्मादयं सर्वलोके नियुद्धसमयक्रमः सर्वशस्त्रविमोक्षेषु न्यायसज्ञो भविष्यति न्यायासमुत्थितैश्चित्रैरङ्गहारैर्विभूषितं यस्मात् युद्धं कृतं ह्येतत् तस्मान्न्यायः प्रकीर्तिता ततो देवेषु निक्षिप्ता द्रुहिणेन महात्मना पुनरिश्वास्त्रजाते च नानाचारी समाकुले पुनर्नाट्यप्रयोगेषु नानाभावसमन्विताः वृत्तिसज्ञाः कृता ह्येताः काव्यबन्धसमाश्रयाः चरितैस्तत्र देवस्य
द्रव्यं यद्यादृशं कृतं ऋषिभिस्तादृशी वृत्तिः कृता पाठ्यादिसम्भवा नाट्यवेदसमुत्पन्ना वा गङ्गाभिनयात्मिका मया काव्यक्रिया हेतो प्रक्षिप्ता द्रुहिणाज्ञया ऋग्वेदात् भारती वृत्तिर्यजुर्वेदात् तु सात्वती कैशिकी सामवेदाच्च शेषा चाधर्वणात् तथा या वाक्प्रधाना पुरुषप्रयोज्या स्त्रीवर्जिता संस्कृतपाठ्ययुक्ता स्वनामधेयैर्भरते प्रयुक्ता सा भारती नाम भवेत्तु वृत्तिः भेदास्तस्यास्तु विज्ञेयाश्चत्वारोऽङ्गत्वमागताः प्ररोचनामुखं चैव वीथिप्रहसनं तथा जयाभ्युदयिनी चैव मङ्गल्या विजयावहा सर्वपापप्रशमनी पूर्वरङ्गे प्ररोचना नडी विदूषको वापि पारिपार्श्विक एव वा सूत्रधारेण सहिता संलापं यत्र कुर्वते चित्रैर्वाक्यै स्वकार्योद्धैर्वीथ्याङ्कैरन्यथापि वा आमुखं तत्तु विज्ञेयं बुधैः प्रस्तावनापि वा आमुखाङ्गान्यतो वक्ष्ये यथावदनुपूर्वशः उत्खात्य कः कथोत्खातः प्रयोगादिशयस्तथा प्रवृत्तकावलगिते पञ्चाङ्गान्यामुखस्य तु उत्खात्यकावलगितलक्षणं कथितं मया शेषाणां लक्षणमहं व्याख्यास्याम्यनुपूर्वशः सूत्रधारस्य वाक्यं वा यत्र वाक्यार्थमेव वा गृहीत्वा प्रविशेत् पात्रं कथोत्खातः स कीर्तितः प्रयोगेऽत्र प्रयोगं तु सूत्रधारः प्रयोजयेत् ततश्च प्रविशेत् पात्रं प्रयोगादिशयो हि सः कालं प्रवृत्तमाश्रित्य वर्णनाय प्रयुज्यते तादाश्रयाच्च पात्रस्य प्रवेशस्तत्प्रवृत्तकम् येषामन्यतमं श्लिष्टं योजयित्वार्थयुक्तिभिः पात्रग्रन्थैरसम्बाधं प्रकुर्यादामुखं बुधः एवमेतद्बुधैर्ज्ञेयमामुखं विविधाश्रयं लक्षणं पूर्वमुक्तं तु वीथ्याः प्रहसनस्य च इत्यष्टार्थविकल्पा वृत्तिरियं भारती मया प्रोक्ता सात्वत्यास्तु विधानं लक्षणयुक्ता प्रवक्ष्यामि या सात्वतेनेह गुणेन युक्ता त्यागेन शौर्येण समन्विता च हर्षोत्कटा संहृतशोकभावा सा सात्वती नाम भवेत्तु वृत्तिः वा गङ्गाभिनयवती सा सत्त्वोत्थानवचनप्रकरणेषु सत्त्वाधिकारयुक्ता विज्ञेया सात्वती वृत्तिः वीराद्भुतरौद्ररसा निरस्तशृङ्गारकरुणनिर्वेदा उद्धतपुरुषप्राया परस्पराधर्षणकृता च उद्धापकश्च परिवर्तकश्च संलापकश्च सङ्घात्यः चत्वारोऽस्य भेदः विज्ञेया नाट्यतत्त्वज्ञैः अहमप्युत्थास्यामि त्वं तावद्दर्शयात्मनः शक्तिम् इति सङ्घर्षसमाश्रयमुत्थितमुत्थापको ज्ञेयः उत्थानसमारब्धानर्थानुत्सृज्य योगवशात् अन्यानर्थान् भजते स चापि परिवर्तको ज्ञेयः साधर्षजो निराधर्षजोऽपि वा विविधवचनसंयुक्तः साधिक्षेपालोको ज्ञेयः संलापकः सोऽपि मित्रार्थकार्ययुक्त्या दैववशादात्मदोषयोगाद्वा सङ्घातभेदजननस्तज्ञैः सङ्घात्यको ज्ञेयः
इत्यष्टार्थविकल्पावृत्तिरियं सात्वती मयाभिहिता कैशिक्यास्विह लक्षणमतः परं सम्प्रवक्ष्यामि या श्लिष्णनेपथ्यविशेषचित्रा स्त्रीसंयुताया बहुनृत्तगीता कामोपभोगप्रभवोपचारा तां कैशिकीं वृत्तिमुदाहरन्ति। नर्म च नर्मस्पुज्ञो नर्मस्फोटोऽथ नर्मगर्भश्च कैशिक्याश्चत्वारो भेदा ह्येते समाख्याताः। आस्थापितशृङ्गारं विशुद्धकरणं निवृत्तवीररसं हास्यप्रवचनबहुलं नर्मत्रिविधं विजानीयात्। ईर्ष्याक्रोधप्रायं सोपालम्भवचनानुवित्थं च आत्मोपक्षेपकृतं सविप्रलम्भं स्मृतं नर्म। नवसङ्गमसम्भोगो रतिसमुदयवेशवाक्यसंयुक्तः ज्ञेयो नर्मस्पुज्ञो ह्यवसानभयात्मकश्चैव। विविधानां भावानां लवैर्लवैरभूषितो बहुविशेषैः असमग्राक्षिप्तरसो नर्मस्फोटस्तु विज्ञेयः। विज्ञानरूपशोभाधनादिभर्त्नायको गुणैर्यत्र प्रच्छन्नं व्यवहरते कार्यवशान्नर्मगर्भोऽसौ। इत्यष्टार्थविकल्पावृत्तिरियं कैशिकी मयाभिहिता अत ऊर्ध्वमुत्थतरसामारभणीं सम्प्रवक्ष्यामि। आरभटप्रायगुणा तथैव बहुकपटवञ्चनोपेता दम्भानृतवचनवती त्वारभटी नाम विज्ञेया। पुस्तावपादप्लुतलङ्घितानि छेद्यानि मायाकृतमिन्द्रजालं चित्राणि युद्धानि च यत्र नित्यं तां तादृशं आरभटीं वदन्ति। संक्षिप्तकावपातौ वस्तुथापनमथापि सम्भेद एते ह्यस्याः भेदा लक्षणमेषां प्रवक्ष्यामि। अन्वर्थशिल्पयुक्तो बहुपुस्तोद्धानचित्रनेपथ्यः संक्षिप्तवस्तुविषयो ज्ञेयः संक्षिप्तको नाम। भयहर्षसमुत्थानं विद्रवविनिपातसम्भ्रमाचरणं क्षिप्रप्रवेशनिर्गमम् अवपातमिमं विजानीयात्। सर्वरससमासकृतं सविद्रवा विद्रवाश्रयं वापि नाट्यं विभाव्यते यत्तत् वस्तुधापनं ज्ञेयम्। संरम्भसमायुक्तो बहुयुद्धनियुद्धकपटनिर्भेदः शस्त्रप्रहारबहुलः संभेदो नाम विज्ञेयः। एवमेता बुद्धिर्ज्ञेया वृत्तयो नाट्यसंश्रयाः रसप्रयोगमासाञ्जे कीर्त्यमानं निबोधत। हास्यशृङ्गारबहुला कैशिकी परिकीर्तिता सात्वती चापि विज्ञेया। वीराद्भुतसमाश्रया रौद्रे भयानके चैव विज्ञेयारभटी बुधैः बीभत्से करुणे चैव भारती सम्प्रकीर्तिता। वृत्त्यन्तयेषोऽभिनयो मयोक्तो वागङ्गसत्त्वप्रभवो यथावत् आहार्यमेवाभिनयं प्रयोगे वक्ष्यामि नेपथ्यकृतं पुनश्च। इति भारतीये नाट्यशास्त्रे वृत्तिभेदाः नाम 20 अध्यायः समाप्तः। धन्यवादः।